ണപതി നമസ്കാരം കളനി സ്ഥനത്തിൻ്റെ ആറാമത് നാരായണീത്സവത്തിലേക്ക് എല്ലാവർക്കും സ്വാഗതം ശ്രീമന്നാരായണീയം ദശകം തൊണ്ണൂറ്റിയേഴ് ഭക്തിയോഗ മഹാത്മ്യം

तदनुभजनतो मंक्षु सिद्धो भवेयम् त्वय्येवन्यस्तचित्तः सुखमयि विचरन् सर्वचेष्टास्त्वदर्थं त्वल्भक्त्यै सेव्यमानानपि चरितचराश्रयन् पुण्यदेशान् दस्यो विप्रेमृगादिष्वपि च सममधीर्मुच्यमाना स्पर्धासूयादिदोष सददमखिलभूतेषु सम्पूचये त्वा त्वल्भावो यावदेषु विशदं तावदेहं ह्युपास्तिं कुर्वन् नैकात्मबोधे झटिति त्वन्मयोऽहं चरे स्यास्य तावद् किमपि न भगवन् प्रस्तुतस्य प्रणाशस्तस्मात् सर्वात्मनैव प्रतिशभमविगं मनोज्ञम् तं चैनं भक्तियोगं दृढयितुमयिमे साध्यमारोग्यमाय दृष्ट्या तत्रापि दुग्धम् मार्कण्डे योगि पूर्वं गणगनि गनि दग्दशब्दायुरुच्चैः सेवित्वा वल्सरं त्वां तव भड निवहये रावयामासमृत्युम् मार्कण्डे स खलु पुनरवित्वत्परः पुष्प सुखरदि षट्पुमंगन्दराणि देवेन्द्र सप्तमस्तं सुरयुवदि मरुमन्मधै मोहैष्यन् योगोष्णप्लुष्यमानैन्न तु पुनरचकते त्वज्जनं नज्जयेत्तः प्रित्याना त्वमधनरसः प्राप्तमानस्य पार्श्वम् तुष्ट्या तुष्टूयमान स तु विविधवलैपितो द्रष्टुम् मायां त्वदीयाम् किल पुनरवृणोद्भक्तितृप्तान्तरात्मा माया दुःखा नस्तदभिमृगयते नूनमाश्चर्यहेतो जगदि स तु जले सम्भ्रमन् वर्षकोडी दीनः प्रैक्षिष्टदूरे वडदळशयनं कञ्चिदाश्चर्यपालं त्वामे वदनसरसि जन्यस्तपादामुलीगम् दृष्ट्वा त्वां हृष्टरोमा त्वरिदमुभगदः स्पष्टु कामो कृतवान् विष्टपौखं भूयो विश्वासवादैर्बहिरनुपतितो वीक्षितस्त्वत्तडाक्षैर्मोदादाश्रेष्ठु कामस्त्वयि विहिततनौ स्वाश्रमे प्रवदासि गौर्या सार्धं तदग्रे पुरभिदधगदस्त्वत्प्रियप्रेक्षणार्थी सिद्धा त्वं त्वं सेवयैव स्मरहि सम्प्रीयते येन तस्मान् मूर्तित्रय्यात्मकस्त्वं ननु सकल नियन्ते सुव्यक्तमासीत् त्रंसेऽस्मिन् सत्यलोके विधिहरिपुरभिन्मन्दिराणि ऊर्ध्वम् ऊर्ध्वम् तेभ्योऽपि ऊर्ध्वं त्वमाया विकृति विरहितो

परिपालयन्तां न्यायेण मार्गेण गोब्राह्मणेभ्यः शुभमस्तु नित्यं लोकासमस्तु भवन्तु कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यद्य सकलम् परस्मै नारायणायेति नारायणेदि <Nhạc> समर् <hình>